चोरस्य आत्मगौरवम्। परिश्रमी कुलदीपः मदिरायाः अक्षक्रीडायाः च दासः अभवत्। सः यावत् धनम् आर्जयति तत्सर्वं दुराभ्यासकारणतः एव व्ययीभवति स्म। तस्य पत्नीपुत्रादयः बुभुक्षया पीडिताः सन्तः कष्टम् अनुभवन्ति स्म। तथापि सः एतत् सर्वम् अजानन् इव मौनेन तिष्ठति स्म। कदाचित् कुलदीपः अस्वस्थः अभवत्। दिने दिने सः क्षीणतां गतः। सः मञ्चतः उत्थातुम् अपि कष्टम् अनुभवति स्म। पत्नीपुत्राः यदा वैद्यम् आह्वातुम् इष्टवन्तः तदा वैद्यः धनं विना औषधदानं निराकृतवान्। वैद्याय दातुं कुलदीपस्य गृहे धनं सर्वथा न आसीत्। कोऽपि तेभ्यः ऋणं दातुम् अपि न इच्छति स्म। तेषु एव दिनेषु दयामयः नाम कश्चित् तं ग्रामं प्रति आगतवान्। सः उदारः आसीत्। निर्निमित्तं सर्वेषां साहाय्यं करोति स्म सः। अनन्यगतिकया कुलदीपस्य पत्नी गौरी साहाय्यं प्रार्थयितुं दयामयस्य समीपं गतवती। दयामयः अवदत्, अहं भवत्याः ऋणं न प्रत्यर्पयामि एव। तेन सह भवत्याः पत्युः चिकित्साम् अपि कारयामि। किन्तु भवत्याः पत्या अनन्तरकाले मम समीपे एव कार्यं करणीयम्। मया उक्ताः नियमाः तेन पालनीयाः। एतद्विषये भवत्याः अङ्गीकारः अस्ति चेत् वदतु इति। दयामयेन उक्ताः नियमाः सामान्याः एव आसन् इत्यतः गौरी तान् नियमान् अनुक्षणम् अङ्गीकृतवती। गौरी झटिति एव अङ्गीकुर्यात् इति दयामयेन न निरीक्षितम् आसीत्। सः आरम्भे न विश्वसितवान् एव। अतः नियमावलीम् एकस्मिन् कागदे विलिख्य गौर्याः हस्ताङ्कनं कारितवान्। पश्चात् सः सेवकान् उक्त्वा कुलदीपं स्वचिकित्सालयं प्रवेशितवान्। पञ्चशेषु दिनेषु एव कुलदीपः पूर्णतया स्वस्थः अभवत्। सः सम्यक् चलितुम् अपि समर्थः जातः। सर्वेभ्यः कृतज्ञताः समर्प्य सः गृहं गन्तुम् उद्युक्तः अभवत्। कुत्र गच्छति भोः? इतः परं भवता मम समीपे एव कार्यं करणीयम् इति दयामयः तम् अवदत्। कुलदीपः दयामयस्य शक्तिम् अभिज्ञातवान् आसीत्। पत्न्या दत्तं वचनमपि स्मृतवान् सः। कथञ्चित् इतः विमोचनं न शक्यम् इति ज्ञातं तेन। अतः सः विना वचनं दयामयेन उक्ते कार्ये आत्मानं योजितवान्। प्रातर्विधेः समाप्तेः अनन्तरं सः पूर्वदिनस्य शीतलं भोजनं प्राप्नोति स्म। चतस्रः घण्टाः निरन्तरं तेन कार्यं करणीयं भवति स्म। अनन्तरमेव गौरी गृहे निर्मितम् उष्णं भोजनम् आनीय ददाति स्म। किञ्चित् कालस्य विश्रान्तेः अनन्तरं पुनरपि चतस्रः घण्टाः तेन कार्यं करणीयं भवति स्म। रात्रौ गौरी भोजनम् आनयति स्म। तदा एव सः पत्नीपुत्रादिभिः सह किञ्चित् कालं यापयितुं शक्नोति स्म। एवम् एव एकः मासः अतीतः। कार्यनिमित्तं यत् वेतनं कुलदीपेन प्राप्तव्यम् आसीत् तत् गौर्ये दत्तवान् दयामयः। वेतनदिने कुलदीपः पत्न्याः पुरतः रोदनं कृतवान्। मां कथञ्चित् इतः मोचयतु। चोरवत् अत्र जीवनयापनं मया सोढुं न शक्यते। भवती तु पुत्रैः सह सुखेन जीवनं यापयन्ती अस्ति। अहं तु अपेक्षितं वस्तु प्राप्तुम् अशक्नुवन् कष्टेन जीवन् अस्मि इति स्वदुःखं प्रकटितवान्। पत्युः परिस्थितिं ज्ञातवती गौरी अपि खिन्ना। पत्युः विषये तस्याः मनसि करुणा उत्पन्ना। सा दयामयसमीपं गत्वा उक्तवती, स्वामिन्, भवता यत् साहाय्यं कृतं तदर्थम् अहम् अत्यन्तं कृतज्ञा अस्मि।
परन्तु भवान् मम पत्या सह चोरेण इव व्यवहरन् अवमाननं कुर्वन् अस्ति। एतेन अहम् अपि कष्टम् अनुभवन्ती अस्मि। यदि भवान् इच्छति तर्हि मम पत्युः स्थाने अहं कार्यं कर्तुं सिद्धा अस्मि। मम पतिं बन्धमुक्तं करोतु। तत् यदि न शक्यं तर्हि न्यूनातिन्यूनं मम पत्युः निमित्तम् उत्तमवस्त्राणां व्यवस्थां वा करोतु इति। गौर्याः वचनं श्रुत्वा दयामयः नियमावल्यां यत् लिखितं तदनुसरमेव आचरन् अस्मि। इतः परम् अस्मिन् विषये भवत्या वक्तव्यं किमपि नास्ति। अहं किमपि कर्तुं न शक्नोमि इति उक्त्वा गौरीं प्रतिप्रेषितवान्। प्रतिदिनं कुलदीपः स्वस्य खेदं पत्न्याः पुरतः प्रकटयति स्म। एकदा सः पत्नीं पतिः पत्नीं विक्रीतवान् इति पुराणेषु श्रूयते। किन्तु भवती तु स्वार्थबुद्ध्या प्रेरिता सती मम सहमतिं विना मां विक्रीतवती खलु। मां विक्रेतुं भवत्याः कः अधिकारः? अहं ग्रामाधिकारिणः समीपं ज्ञात्वा सर्वं निवेदयिष्यामि। अन्यः मार्गः न दृश्यते एव इति अवदत्। गौरी चिन्तितवती, मम कारणतः पत्युः विषये अन्याय्यं भवत् अस्ति इति। एतत् सा सोढुं न शक्ता। अतः सा ग्रामाधिकारिणः गृहं गत्वा मम पत्युः साहाय्यं करोतु इति वदन्ती प्रवृत्तं सर्वं निवेदितवती। गौर्याः वचनं श्रुत्वा ग्रामाधिकारी आश्चर्यचकितः अभवत्। झटिति सः दयामयम् आहूय गौर्या कृतं दोषारोपं श्रावितवान्। तदा दयामयः निर्भयम् उक्तवान्, मया पूर्वमेव सर्वे नियमाः स्पष्टरूपेण श्राविताः आसन्। तान् नियमान् अङ्गीकृत्य एव गौर्या अनुमतिपत्रे हस्ताङ्कं कृतम् आसीत्। मम कारणतः एतस्य कुटुम्बस्य साहाय्यं भवत् अस्ति। एतरेषाम् अपेक्षया कुलदीपद्वारा अहम् अधिकं कार्यं कारयामि इति तु सत्यमेव। किन्तु अहं तस्मै वेतनमपि अधिकं ददामि। मया एवम् आचरितम् इत्यतः कुलदीपः मदिरासेवनादिकं त्यक्तवान् अस्ति। गृहव्ययानन्तरम् अपि प्रतिमासं किञ्चित् धनम् अवशिष्टं भवति। यदि अग्रे एवमेव अनुवर्तेत तर्हि केषुचित् मासेषु एव गौरी क्षेत्रमेकं क्रेतुं शक्नुयात् इति। तदा ग्रामाधिकारी, जीवने धनमेव सर्वस्वं नास्ति। जनाः आत्मगौरवेण जीवनं कर्तुम् इच्छन्ति। कुलदीपः मदिरासेवनादिकं यत् करोति तेन भवतः का हानिः? मदिरासेवनम् अपराधाय न खलु इति पृष्टवान्। तदा दयामयः, कुलदीपः चोरः अस्ति, तथापि भवतः दृष्ट्या सः दण्डार्हः न। अतः मया मध्ये प्रवेशः कृतः इति उक्तवान्। कुलदीपः चोरः इति साधयतु तावत्। यदि सः अपराधी इति ज्ञायते तर्हि अहं स्वयं तं कारागृहं प्रेषयिष्यामि इति उक्तवान् ग्रामाधिकारी। तदा दयामयः, तर्हि श्रूयताम्। अस्माकं समाजे एकैकस्यापि जनस्य किमपि दायित्वं भवत्येव। मातापित्रोः पत्नीपुत्राणां च पोषणकरणं तस्मिन् एव कर्तव्ये अन्तर्भवति। यदि एतत् कर्तव्यं सः समीचीनतया निर्वहति तर्हि एव अवशिष्टं धनं सः इच्छानुसारं व्ययीकर्तुं शक्नोति। किन्तु कुलदीपः स्वकर्तव्यं नानिरूढवान्। न केवलं तावत्, प्राप्तं वेतनमपि सः स्वनिमित्तमेव व्ययीकरोति स्म। अतः अहं तं चोरं भावयामि। गौरी तं चोरं मदधीनं कृतवती। अहं तम् उचिते बन्धने स्थापयित्वा योग्यप्रजां कर्तुं प्रयत्नं कृतवान्। अग्रे कदाचित् कुलदीपः धनिकः भवतु इत्येव मम अपेक्षा। तदर्थं मया योग्या व्यवस्था करणीया आसीत्। पत्नीपुत्राः बुभुक्षिताः सन्तः कष्टम् अनुभवन्ति चेदपि सः मद्यपानादिकविषये आसक्तः सन् सुखेन जीवनं यापयति। किम् एतत् उचितम्?
तस्य आत्मगौरवस्य प्रश्नः एव अत्र उदेति। आलसस्य, स्वार्थिनः, दायित्वहीनस्य च दण्डनम् एवमेव करणीयम् इति क्रोधेन विवृतवान्। तदा ग्रामाधिकारी गौरी च वस्तुस्थितिम् ज्ञातवन्तौ। गौरी दयामयं नमस्कुर्वती क्षमां याचितवती। कुलदीपः पत्न्याः द्वारा विषयं ज्ञात्वा आम्, अहं चोरः एव। दयामयेन मद्विषये यत् आचरितं तत् सम्यक् एव आसीत्। अहं दण्डार्हः इत्यत्र नास्ति संशयः इति अवदत्। एतया घटनया कुलदीपे महन् परिवर्तनं जातम्। वर्षाभ्यन्तरे दयामयः तस्मै उत्तमवस्त्राणि दत्त्वा तं गृहं प्रेषितवान्। अनन्तरं कुलदीपः दुर्व्यसनेभ्यः दूरे एव अतिष्ठत्। कथा समाप्ता।